समाख्या पद्धति ही श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि वंदे विष्णुपदासक्तं तमर्षिं तां च पादुकां यथार्थाषटजित्संज्ञा मच्चित्तविजयाद्ययोः वंदे विष्णुपदासक्तं तमर्षिं तां च पादुकां यथार्थाषटजित्संज्ञा मच्चित्तविजयाद्ययोः वंदे विष्णुपदासक्तं तमर्षिं तां च पादुकां यथार्थाषटजित्संज्ञा मच्चित्तविजयाद्ययोः द्रमिडोपनिषन्निवेशशून्यान् अपि लक्ष्मीरमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा शठकोपस्वयमेव माननीयः द्रमिडोपनिषन्निवेशशून्यान् अपि लक्ष्मीरमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा शठकोपस्वयमेव माननीयः द्रमिडोपनिषन्निवेशशून्यान् अपि लक्ष्मीरमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा शठकोपस्वयमेव माननीयः नियतं मणिपादुके दधानः समुनिस्ते शठकोपयित्यभिख्याम् त्वदुपाश्रितपादजातवंशप्रतिपत्यै परमाततानरूपम् नियतं मणिपादुके दधानः समुनिस्ते शठकोपयित्यभिख्याम् त्वदुपाश्रितपादजातवंशप्रतिपत्यै परमाततानरूपम् नियतं मणिपादुके दधानः समुनिस्ते शठकोपयित्यभिख्याम् त्वदुपाश्रितपादजातवंशप्रतिपत्यै परमाततानरूपम् मुनिना मणिपादुके त्वया च प्रथिताभ्याम् षटकोपसंज्ञयैव द्वितयम् सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः मुनिना मणिपादुके त्वया च प्रथिताभ्याम् षटकोपसंज्ञयैव द्वितयम् सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः मुनिना मणिपादुके त्वया च प्रथिताभ्याम् षटकोपसंज्ञयैव द्वितयम् सकलोपजीव्यमासीत् प्रथमेन श्रुतिरन्यतस्तदर्थः आकर्ण्यकर्णामृतमात्मवन्तः गाथासहस्रम् षटकोपसूरेः मञ्जुप्रणादाम् मणिपादुके त्वाम् तदेकनामानमनुस्मरन्ति आकर्ण्यकर्णामृतमात्मवन्तः गाथासहस्रम् षटकोपसूरेः मञ्जुप्रणादाम् मणिपादुके त्वाम् तदेकनामानमनुस्मरन्ति आकर्ण्यकर्णामृतमात्मवन्तः गाथासहस्रम् षटकोपसूरेः मञ्जुप्रणादाम् मणिपादुके त्वाम् तदेकनामानमनुस्मरन्ति यः सप्तपर्वव्यवधानतुङ्गाम् शेषत्वकाष्ठामभजन् मुरारेः तस्यापि नामोद्वहना त्वयासौ लघूकृतोऽभूच्छटकोपसूरिः यः सप्तपर्वव्यवधानतुङ्गाम् शेषत्वकाष्ठामभजन् मुरारेः तस्यापि नामोद्वहना त्वयासौ लघूकृतोऽभूच्छटकोपसूरिः यः सप्तपर्वव्यवधानतुङ्गाम् शेषत्वकाष्ठामभजन् मुरारेः तस्यापि नामोद्वहना त्वयासौ लघूकृतोऽभूच्छटकोपसूरिः शय्यात्मना मधुरिपोरसिशेषभूता पादाश्रयेण च पुनर्द्विगुणीकृतम् तत् भूयोऽपि भागवत शेषतया तदेव व्यङ्क्तुम् पदावनि शठारिपदम् बिभर्षि शय्यात्मना मधुरिपोरसिशेषभूता
पादाश्रयेन च पुनर्द्विगुणीकृतं तत् भूयोऽपि भागवत शेषतया तदेव व्यङ्क्तुम् पदावनिषठारिपदम् बिभर्षि शय्यात्मना मधुरिपोरसिशेषभूता पादाश्रयेन च पुनर्द्विगुणीकृतं तत् भूयोऽपि भागवत शेषतया तदेव व्यङ्क्तुम् पदावनिषठारिपदम् बिभर्षि पद्येन देवि शठकोपमुनिस्तवासीत् तस्यापि नाम वहनान्मणिपादुके त्वम् शेषी बभूव युवयोरपि शेषसायी शेषम् त्वशेषमपि शेषपदे स्थितम् वः पद्येन देवि शठकोपमुनिस्तवासीत् तस्यापि नाम वहनान्मणिपादुके त्वम् शेषी बभूव युवयोरपि शेषसायी शेषम् त्वशेषमपि शेषपदे स्थितम् वः पद्येन देवि शठकोपमुनिस्तवासीत् तस्यापि नाम वहनान्मणिपादुके त्वम् शेषी बभूव युवयोरपि शेषसायी शेषम् त्वशेषमपि शेषपदे स्थितम् वः विन्ध्यस्तम्भादविहतगतेर्विश्वगाचान्तसिन्धोः कुम्भीसूनोरसुरकमलग्रासिनस्वैरभाषा नित्यम् जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते प्राचीनानाम् श्रुतिपरिषदाम् पादुके पूर्वगण्या विन्ध्यस्तम्भादविहतगतेर्विश्वगाचान्तसिन्धोः कुम्भीसूनोरसुरकमलग्रासिनस्वैरभाषा नित्यम् जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते प्राचीनानाम् श्रुतिपरिषदाम् पादुके पूर्वगण्या विन्ध्यस्तम्भादविहतगतेर्विश्वगाचान्तसिन्धोः कुम्भीसूनोरसुरकमलग्रासिनस्वैरभाषा नित्यम् जाता शठरिपुतनोर्निष्पतन्ती मुखात्ते प्राचीनानाम् श्रुतिपरिषदाम् पादुके पूर्वगण्या शठकोप इति समाख्या तवरङ्गधुरीण पादुके युक्ता सूते सहस्रमेवम् सूक्ति स्वयमेव यन्मया भवति शठकोप इति समाख्या तवरङ्गधुरीण पादुके युक्ता सूते सहस्रमेवम् सूक्ति स्वयमेव यन्मया भवति शठकोप इति समाख्या तवरङ्गधुरीण पादुके युक्ता सूते सहस्रमेवम् सूक्ति स्वयमेव यन्मया भवति इति श्रीपादुकासहस्रे समाख्यापद्धतिः द्वितीया कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।